आदित्यहृदयस्तोत्र। ततो युद्धपरिश्रान्त समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धास समुपस्थितं दैवतैश्च समागम्य द्रष्टुम् अभ्यागतो रणम् उपगम्याब्रवीद रामम् अगस्त्यो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वान् अरिन्वत्स समरे विजयिष्यसे आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावह जपं नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिम् अन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पतिगभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो यपाम्पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनु वायुर्वह्निः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानु हिरण्यरेतादिवाकरः हरिदश्वः सहस्रार्चि सप्तसप्तिः मरीचिमान् तिमिरो मन्थनः शम्भु त्वष्टा मार्तण्डकोऽंशुमान् हिरण्यगर्भः शिशिरः तपनो यस्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यज्योत्सामपारगः धनवृष्टिरपां मित्रो विन्ध्यवीतिप्लवङ्गमः आतपी मण्डली मृत्यु पिङ्गला सर्वतापनः कविः विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन् नमोऽस्तु ते नमः पूर्वाय गीरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तुते ब्रह्मेशानाच्युतेशाय शूरायादित्यवर्चसे भास्वते सर्वभक्षाय रुद्राय वपुषे नमः तमोघ्नानहिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामिकराभाय हरये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वै भूतं तमेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोतॄणां देवाश्च ऋतवश्चैव ऋतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः एनम् आपत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघव पूजस्त्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि
एवम् उक्त्वा ततोऽगस्त्यो जगाम स यथा गतम् एतत् श्रुत्वा महातेजा नष्टशोकोऽभवत्तदा धारयामास सुप्रीतो राघवा प्रयतात्मवान् आदित्यं प्रेक्ष्य जपत्वेदं परं हर्षम् अवाप्नवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य रुष्टात्मा जयार्थं समुपागमत् सर्वयत्नेन महता वृत्तस्तस्य वधे भवत् वीरवदन निरीक्ष्य रामं मुदितमनः परमं प्रहृष्यमाणः वीरपतिसंक्षयं विदित्वा शूरगणमध्यगतो वचस्त्वरेति इति वाल्मीकि रामायणोक्त आदित्यहृदयं समाप्तम्।